ध्यायेत् सर्वविघ्नोपशान्तये आपतापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां विधिनाशनं द्विषतां कालदण्डनं रामचन्द्रं नमाम्यहम् मनोज्जवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् इति रामायणे वाल्मीकिरामायणे आदिकाव्ये सुन्दरकाण्डे तृतीयो सर्गः. We will commence the recital. Kindly hear, and if there is any problem in the audio, kindly let me know. So can hear properly. We can hear very well, sir. निशिलंकां महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतोयाढ्यां पुरीं रावणपालितां शारदाम्बुधरप्रक्षैर्भवनैरुपशोभितां सागरोपमनिर्घोषां सागरानिलसेवितां सुपुष्टबलसङ्घुष्टां यथैव विटपावतीं चारुतोरणनिर्यूहां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युत्घ्नाकीर्णां ज्योतिर्मार्गनिषेवितां मन्दमारुतसञ्चारां यथेन्द्रस्यामरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः पताकाभिरणङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फाटिकान्तरपांसुभिः चारुसंयवनोपेतैः खमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्घुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादितां वस्वोकसारा प्रतिमां तां वीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं रम्यां राक्षसाधिपतेः शुभाम् अनुत्तमां बुद्धियुतां चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकवेः प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविधयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्यतु महाबाहू राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः तां रत्नवसनोपेतां कोष्ठागारावतंसकां यन्त्रागारस्तनीं वृद्धां प्रमदामिव भूषितां तां नष्टतिमिरां दीप्तैर्भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः अथ सा हर्षार्दूलं प्रविशन्तं महाबलं नगरी स्वेन रूपेण ददर्श पवनात्मजं सा तं हरिवरं दृष्ट्वा लङ्कारावणपालिता स्वयमेवोत्थिता तत्र विकृतारणदर्शना पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजं कस्त्वं केन च कार्येण इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अथ तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपनयना पुरद्वारेव तिष्ठसि किमर्थं चापि मां वृद्ध्वा निर्भर्त्सयसि दारुणा हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमां
न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गम सर्वतः परिरक्षामि ह्येतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितशैलैवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आवभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाच्यं बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालितां न शक्यमद्य ते द्रष्टुं पुरीयं वानराधमा ततः स कपिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथागतम् ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलो लङ्कया ताडितो भृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनां हनुमान् क्रोधमूर्च्छितः स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृतानादर्शना ततस्तु हनुमान् प्राज्ञस्तां दृष्ट्वा विनिपातितां कृपां चकार तेजस्वी मन्यमानस्त्रियं तु तां ततो वै भृशसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम निर्जिताहं त्वया वीरविक्रमेण महाबल इदं तु तथ्यं शृणु वै ब्रुवन्त्या मे हरीश्वर स्वयंभुवा पुरा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चिद्विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतं स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयंभू विहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालितां विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि प्रविश्य शापोपहतां हरीश्वर शुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये सुन्दरकाण्डे तृतीयः सर्गः। How was the audio? You were able to hear? Yes, sir. Okay. Now we will be continuing with the fourth kanda. Yeah, yes, it's clear, very clear. Okay, sure. अथ चतुर्थः सर्गः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं
विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महा चक्रेधपादं सव्यं च शत्रूणां सतुमूर्धनि प्रविष्टः सत्त्वसम्पन्नो दिशायां मारुतात्मजः Yeah. महापथमास्थाय मुक्ता पुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्याम् अभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेघैः पुरी रम्या भवासेद्यौरिवाम्बुदैः प्रजज्वालतदालङ्कारक्षोगणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्राव मधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव शुश्राव काञ्चीनिनदं नूपुराणाञ्च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेडितांश्च ततस्ततः शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातुधानान् ददर्श सः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षोबलं महत् ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् कराळान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टसाशनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः सतता तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिपरिखाभिरलङ्कृतं प्राकारावृतमत्यन्तं ददर्श स महाकविः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातुधानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश महाकपिः सहेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं परार्च्यकालागुरुचन्दनाक्तं स रावणान्तः पुरमाविवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकिये सुन्दरकाण्डे चतुर्थः सर्गः। अथ पञ्चमः सर्गः। ततः समध्यङ्गतमं शुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं
लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमथाभियान्तं या भाति लक्ष्मीर्भुवमन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुणिशाकरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेतैवोच्चशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्को महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रस्तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृत्तरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्री स्वनाः कर्मसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिः कुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिकं क्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभन्त्यस्तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातुधानान् ननन्द दृष्ट्वा स च तान् सुरूपान् नानागुणान् आत्मगुणानुरूपान् विद्योतमानान् सतदानुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान् ततो वरार्हाः सुविशुद्धभावास्तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुप्रभावाः श्रियाज्वलन्ती स्त्रपयोपगूढा निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढा यथा विहङ्गाः कुसुमोपगूढाः अन्याः पुनर्हर्म्यतलोपविष्टास्तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः प्रिया धर्मपरानिविष्टा ददर्श धीमान् मदनाभिविष्टाः अप्रावृताः काञ्चन राजिवर्णाः काश्चित् परार्थ्यास्तपनीयवर्णाः पुनश्च काश्चित् शशलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामाः सुप्रीतियुक्ताः प्रसमीक्ष्य रामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानाञ्च ददर्शमालाः शतह्रदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां पथि स्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामेक्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां कृष्णार्दितां सानुसृतास्रकण्ठीं पुरा वरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीं हव्यक्तरेखामिव चन्द्ररेखां पांसुक्तिग्धामिव हेमरेखां
क्षतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखां सीतां पश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्दैवाचिरस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे पञ्चमः सर्गः। अथ षष्ठः सर्गः। स निकामं विमानेषु विषण्णः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः आससादाधलक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेण अर्कवर्णेन भास्करेणाभिसंवृतं रक्षितं राक्षसैर्घोरैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैश्चन्दनयायिभिः सिंहव्याघ्रतनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परार्थ्यासनभाजनं महारथसमावासं महारथमहासनं दृश्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसम्भ्रादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्चागरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रस्वननिस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहाद्गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणोऽह्य सन्त्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तदा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगाम हरियूथपः जम्बुमालेः सुमालेश्च जगाम हरिसत्तवः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः धूम्राक्षस्य च सम्पातेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च शुकनासस्य वक्रस्य शठस्य विकटस्य च ब्रह्मकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य नादिनः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च कराळस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणः क्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतामृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादाधलक्ष्मीवान् राक्षसेन्द्रनिवेशनम्
रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षः पतेर्गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चैव हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षाया मैरावतसमान् युधि निहन्त्रून् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्धर्षान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालपरिच्छन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालं समन्ततः धीरनिष्ठितकर्मां तं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजाथ तद्वेश्मरश्मिवानिवरश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च मुक्षानि ददर्श हरियूथपः मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्बाधं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां न्यनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे षष्ठः सर्गः। अथ सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं निवेशनानां विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्माद्रिषु चन्द्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोऽधिपस्यात्मबलानुरूपं गृहोत्तमं च महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तटिद्भिरम्भोदवदर्च्यमानं हंसप्रवेकैरिव वाक्यमानं श्रियायुतङ्खे सुकृतां विमानं यथा नगाग्रं बहुधातु चित्रं यथा नभश्च ग्रहचन्द्रचित्रं ददर्श युक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं
भीष्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानास्तु गजाः सुहस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरम् ततः सतां कपिरभिपत्य पूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितः पतिगुणवेगनिर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुषः प्रविचरतो महात्मनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे सप्तमः सर्गः। अथ अष्टमः सर्गः। सतस्य मध्ये भवनस्य संस्थितं महद्विमानं मणिवज्रचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः तदप्रमेयाप्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवङ्गतं वायुपथप्रतिष्ठितं व्यराजतादित्यपथस्य लक्ष्मवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवत् न ते विशेषानि यताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपःसमाधानपराक्रमार्जितं मनःसमाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनम् मनःसमाधाय तु शीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महर्धिनां यशस्विनामग्र्यमुदामिमालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभितानना महाशना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणाः सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे अष्टमः सर्गः। अथ नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णमायतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादाधलक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसंबाधं रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तन्नक्रमकराकीर्णं तिमिङ्गिलझषाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरं या हि वैश्रवणे लक्ष्मीर्याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा रुद्धि रक्षो गृहेष्विह
तस्य हर्म्यस्य मध्यस्थं वेश्म चान्यत् सुनिर्मितं बहुनिर्यूह संकीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम् परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरं कूटागारैः शुभाकारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम् कूटागारैर्पराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोहमहाकपिः तत्रस्थः सतदा गन्धं पानभक्ष्यान्नसम्भवं दिव्यं सम्मूर्च्छितं जिघ्रद्रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमं पित एहि इत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितशालां ददर्श महतीं शुभां रावणस्य मनः कान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविभूषितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैर्रुजुभिरच्युच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीव विस्तीर्णां सराष्ट्रगृहमालिनीं नारितां मत्तविहगैर्दिव्यगन्धाधिवासितां परार्थ्यास्तरणोपेतां रक्षोधिपनिषेवितां धूम्रामकरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनःसंह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियस्सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्येयं पुरी भवेत् सिद्धिर्व्येयं परा हि स्यादित्यमन्यतमारुतिः प्रध्यायतैवापश्यत् प्रदीप्तांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानाञ्च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानाञ्च प्रदीप्तेत्यभ्यमन्यत ततो पश्यत् कुथाशीनं नानावर्णाम्बरस्रजं सहस्रं वर्णारीणां नानावेशविभूषितं परिवृत्ते अर्धरात्रे तु पाननिद्रावशङ्गतं क्रीडित्वोपरतं रात्रौ सुष्वापबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षाणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बुभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यतः श्रीमानुपपत्या महाकविः मेनेः गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शिशुभे शाला ताभिस्त्रीभिर्विराजिता शारदीव प्रसन्नाद्यौ स्ताराभिरभिशोभिता स च ताभिः परिवृतः शिशुभे राक्षसाधिपः यथा किडुपति श्रीमां स्ताराभिरभिसंवृतः
यास्त्यवन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाः काश्चित्काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारावृताश्चान्याः काश्चिद्विस्रस्तवाससः व्याविद्धरशनादामाः किशोर्य इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्लालता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुत्कटाः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासाञ्च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाश्चक्रवाकोपशोभिताः आपदा इव तारेजुर्जघनैः पुलिनैरिव किङ्किणी जालसङ्कोशास्ता हेमविपुराम्बुजाः भावग्राहा यशस्तीराः सुप्ता नद्यैवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां जाधूयन्ते पुनः पुनः ताः पताकायुवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासशिषेवे रावणं तदा रावणाननशङ्काश्च काश्चिद्रावणयोषितः मुखानि स्म सपत्नीनामुपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्य विभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काश्चित् पुनर्भुजम् अपरात्वङ्कमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकटीपृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यभुजसूत्रेण स्त्रीमालाग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयं व्यतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् कुचितेष्वपि सुव्यक्तं नतासां योषितां तदा विवेकशक्त्याधातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्तानिमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च याः कन्यास्तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धा न चान्यकामापि न चान्यपूर्वा विनावरार्हां जनकात्मजां ताम् न चाकुलीना न च हीनरूपा नादक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा यथा राक्षसराजभार्या सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्तयदार्तरूपो ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टवनार्यकर्म इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे नवमः सर्गः।
Mute. We have completed up to 9 sargas today. It's a fairly very good proportion we have done it, and I think we have covered more than about 270 mantras today also. I think as we will go about, we will slowly increase, because the sargas are very small. So we would be able to keep our time, because of a conclusion for the 6th April Ramanavami. So with this, we are progressing. I think thank you for all your cooperation. Now we will conclude today's session with because our concluding mantras, praying for the benefit of the entire world, as well as each and everyone who have participated and those who are happen to listen, even those who are not hearing. Everyone get the benefit of it. We will say the Mangala Sloka and conclude today. Swasti Prajavata Paripalayantam Nyayena Margena Mahimahimsa Gobramnebhyo Samavastu Nityam Loka Samasta Sukhino Bhavantu Kale Varshatu Pajjanto Prithvi Satyasalini Teshoyam Shobharayito Brahmana Santu Nirbhayaha Ramaya Ramapadraya Ramachandraya Vedase Raghunathaya Nathaya Sitaya Pate Namaha Mangalam Koslendraya Mahaniya Gunabje Chakravarti Dhanujaya Sarvabhaumaya Mangalam Kayena Vacha Manasendriyaiva Buddhyatmana va Anushkruto Svabhavat Karomi Yattat Sakalam Parasmai Narayanaayeti Samarpayami. Thank you. I think we will next meet the next Saturday. Tomorrow we are having the explanation or the details, what we have recited all the 9 surgas. We will give a brief sort of explanation as to some of the important things that has come about. One of the most important thing is he has seen the Pushpaka Vimanam and he has seen the palaces. And not only that, he has seen the people, their attitudes and all. And he is also just telling about how, because the economy of the Ravana's entire the regime was there, how, because they are rolling in the wealth, as well how people were not having any discomfort whatsoever. All those things have been beautifully described in Sanskrit. We will give a gist of it, briefly tomorrow. Tomorrow with the same time we will have the session. Thank you. Thank you very much. Thank you. Thank you. We will see you tomorrow again. Okay, good night. Good night. Good night. Good night. Thank you.